ॐ दुर्गां शिवां शान्तिकरीं ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शुभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनमितां प्रणमामि सदा उमां। बिन्दस्थां बिन्धनिलयां दिव्यस्थाननिवासिनीं योगिनीं युगमातां च चण्डिकां प्रणमाम्यहम्। ईशानो मातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं। यो इदं पठति स्तोत्रं शृणुयाद्वापि यो नरः सोमुक्तः सर्वपापेभ्यो मुदते दुर्गया सह इति कुब्जिकास्तन्त्रे दुर्गास्तोत्रं समावत्। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके उमे ब्रह्माणि कौमारी विश्वरूपे प्रसीद मे। भगवती भयच्छेदे कात्यायनी च कामदे कालकृत् कौशिके तं हि कात्यायनी नमस्तुते। प्रचण्डे पुत्रदे नित्यां सुप्रीते सुरनायिके कुलद्योतो करे चोग्री जयं देहि नमस्तुते।